जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 51 श्लोक नंबर 1। अथ एकपञ्चाशः सर्गः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रस्तमुवाच दशाननम्। अहं सुग्रीवसन्देशादिह प्राप्तस्तवान्तिके राक्षसेश हरीशस्त्वां भ्राता कुशलमब्रवीत्। भ्रातुशृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थसहितं वाक्यमिह चामुत्र चक्षमम्। राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः। ज्येष्ठस्तस्य महाबाहुः पुत्रः प्रियतरः प्रभुः पितुर्निदेशान्निष्क्रान्तः प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः। तस्य भार्या जनस्थाने भ्रष्टा सीतेति विश्रुता वैदेहस्य सुता राज्ञो जनकस्य महात्मनः। मार्गमाणस्तु तां देवीं राजपुत्रः सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण च सङ्गतः। तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं सुग्रीवस्यापि रामेण हरिराज्यं निवेदितुम्। ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं सुग्रीवस्थापितो राज्ये हरिवृक्षाणां गणेश्वरः। त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः स तेन निहतः सङ्ख्ये शरेणैकेन वानरः। स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः। तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यदश्चोपरि चाम्बरे। वैनतेयसमः केचित् तत्रानिलोपमाः असङ्गगतयः शीघ्रा हरिवीरा महाबलाः। अहं तु हनुमान्नाम मारुतस्यौरसः सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतम्। समुद्रं लङ्घयित्वैव पांतिदृक्षुरिहागतः भ्रमता च मया दृष्टा गृहे ते जनकात्मजा। तद्भवान् दृष्टधर्मार्थस्तपः कृतपरिग्रहः परदारान् महाप्राज्ञ नोपरोद्धुं त्वमर्हसि। न हि धर्मविरुद्धेषु बह्वपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः। कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शराणामग्रतस्थातुं शक्तो देवासुरेष्वपि। न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य विलीकं यः कृत्वा सुखमवाप्नुयात्। तत्त्रिकालहितं वाक्यं धर्म्यमर्थानुयायी च मन्यस्व नरदेवाय
जानकी प्रतिदीयताम्। दृष्टा हि यं मया देवी लब्धं यदिह दुर्लभम्। उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः। लक्षितेयं मया सीता तथा शोकपरायणा। गृहेयां नाभिजानासि पञ्चास्यामिव पन्नगीम्। नेयं जरयितुं शक्या सासुरैरमरैरपि। विषसंस्पृष्टमत्यर्थं भुक्तमन्नमिवौजसा। तपःसन्तापलब्धस्ते सोऽयं धर्मपरिग्रहः। न स नाशयितुं न्याय आत्मप्राणपरिग्रहः। अवध्यतां तपोभिर्यां भवान् समनुपश्यति। आत्मनः सासुरैर्देवैर्हेतुस्तत्राप्ययं महान्। सुग्रीवो न च देवोऽयं न यक्षो न च राक्षसः। मानुषो राघवो राजन् सुग्रीवश्च हरीश्वरः। तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि। न तु धर्मोपसंहारमधर्मफलसंहितं। तदेव फलमन्वेति धर्मश्चाधर्मनाशनः। प्राप्तं धर्मफलं तावद् भवता नात्र संशयः। फलमस्माप्य धर्मस्य क्षिप्रमेव प्रपत्स्यसे। जनस्थानवधं बुद्ध्वा वालिनश्च वधं तथा। रामसुग्रीवसख्यं च बुद्ध्यस्व हितमात्मनः। कामं खल्वहमप्येकः स वाजिरथकुञ्जरां। लङ्कां नाशयितुं शक्तस्तस्यैष तु न निश्चयः। रामेण हि प्रतिज्ञातं परिऋक्षगणसन्निधौ। उत्सादनममित्राणां सीतायैस्तु प्रदर्शिता। अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः। न सुखं प्राप्नुयादन्यः किं पुनस्तद्विधो जनः। यां सीतेत्यभिजानासि येयं तिष्ठति ते गृहे। कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीम्। तदलं कालपाशेन सीता विग्रहरूपिणा। स्वयं स्कन्धावसक्तेन क्षेममात्मनि चिन्त्यताम्। सीतायास्तेजसा दग्धां रामकोपप्रदीपितां। दह्यमानामिमां पश्य पुरीं साटप्रतोलिकाम्। स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान्। भोगान् दारांश्च लङ्काञ्च मा विनाशमुपानय। सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम। रामदासस्य दूतस्य वानरस्य विशेषतः। सर्वान् लोकान् सुसंहृत्य स भूतान् सचराचरान्। पुनरेव तथा स्रष्टुं शक्तो रामो महायशाः। देवासुरनरेन्द्रेषु यक्षरक्षोरगेषु च विद्याधरेषु नागेषु गन्धर्वेषु मृगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः। सर्वत्र सर्वभूतेषु सर्वकालेषु नास्ति सः। यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं। सर्वलोकेश्वरस्येह कृत्वा विप्रियमीदृशम्। रामस्य राजसिंहस्य दुर्लभं तव जीवितम्। देवाश्च दैत्याश्च निशाचरेन्द्र
गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ता समरेषु सर्वे। ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रः वा स्थातुं न शक्ता युधि राघवस्य। न सौष्ठवोपेतमदीनवादिनः कपेर्निशम्या प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वधं महाकपेः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 51 सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।